ఓం శ్రీ సాయిరాం. భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య చరణారవిందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణా తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. గత 3 వారాలుగా మనం తైత్తిరీయ ఉపనిషత్తులోని బ్రహ్మానందవల్లిని నేర్చుకుంటూ వచ్చాం. ఈనాడు మనం ఆఖరి భాగాన్ని నేర్చుకుందాం. క్లాస్ ప్రారంభించే ముందు మనం గణపతి ప్రార్థనను చెప్పుకుందాం. గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. నేను ఒకసారి చెప్తాను, తిరిగి మీరు 2 సార్లు దాన్ని చెప్పండి. భీషాస్మాద్వాతః పవతే भीषास्माद्वातः पवते भीषास्माद्वातः पवते భీషోదేతి సూర్యః भीषोदेति सूर्यः भीषोदेति सूर्यः భీషాస్మాదగ్నిశ్చేంద్రశ్చ भीषास्मादग्निश्चेन्द्रश्च भीषास्मादग्निश्चेन्द्रश्च మృత్యుర్ధావతి పంచమ ఇతి मृत्युर्धावति पञ्चम इति मृत्युर्धावति पञ्चम इति సైషానందస్య सैषानन्दस्य सैषानन्दस्य మీమాగుంసా భవతి मीमागुंसा भवति मीमागुंसा भवति సైషానందస్య మీమాగుంసా భవతి सैषानन्दस्य मीमागुंसा भवति सैषानन्दस्य मीमागुंसा भवति యువా స్యాత్ సాధు యువాధ్యాయకః युवा स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवाध्यायकः ఆశిష్ఠో దృఢిష్ఠో బలిష్ఠః आशिष्ठो दृढिष्ठो बलिष्ठः आशिष्ठो दृढिष्ठो बलिष्ठः తస్యేయం పృథివీ तस्येयं पृथिवी సర్వా విత్తస్య పూర్ణా స్యాత్ सर्वा वित्तस्य पूर्णा स्यात् सर्वा वित्तस्य पूर्णा स्यात् తస్యేయం పృథివీ సర్వా విత్తస్య పూర్ణా స్యాత్ तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् స ఏకో మానుష ఆనందః स एको मानुष आनन्दः स एको मानुष आनन्दः ते ये శతం మానుష ఆనందాః ते ये शतं मानुषा आनन्दाः ते ये शतं मानुषा आनन्दाः స ఏకో మనుష్య గంధర్వాణామానందః स एको मनुष्यगन्धर्वाणामानन्दः स एको मनुष्यगन्धर्वाणामानन्दः శ్రోత్రియస్య చాకామః తస్య श्रोत्रियस्य चाकामः तस्य
श्रोत्रियस्य चाकामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः ते ये शतं मनुष्यगन्धर्वाणामानन्दाः ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः स एको देवगन्धर्वाणामानन्दः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः ते ये शतं देवगन्धर्वाणामानन्दाः ते ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां स एकः पितॄणां स एकः पितॄणां चिरलोकलोकानामानन्दः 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 स एकः पितॄणां चिरलोकलोकानामानन्दः स एकः पितॄणां चिरलोकलोकानामानन्दः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां स एक आजानजानां स एक आजानजानां देवानामानन्दः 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 स एक आजानजानान् देवानामानन्दः स एक आजानजानां देवानामानन्दः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतमाजानजानान् देवानामानन्दाः ते ये शतमाजानजानां देवानामानन्दाः ते ये शतमाजानजानां देवानामानन्दाः स एकः कर्मदेवानां देवानामानन्दः स एकः कर्मदेवानां देवानामानन्दः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति ये कर्मणा देवानपि यन्ति ये कर्मणा देवानपि यन्ति श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं कर्म देवानां देवानामानन्दाः ते ये शतं कर्म देवानां देवानामानन्दाः ते ये शतं कर्म देवानां देवानामानन्दाः स एको देवानामानन्दः स एको देवानामानन्दः
स एको देवानामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं देवानामानन्दाः ते ये शतं देवानामानन्दाः ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः स एक इन्द्रस्यानन्दः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतमिन्द्रस्यानन्दाः ते ये शतमिन्द्रस्यानन्दाः ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः स एको बृहस्पतेरानन्दः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं बृहस्पतेरानन्दाः ते ये शतं बृहस्पतेरानन्दाः ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः स एकः प्रजापतेरानन्दः स एकः प्रजापतेरानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं प्रजापतेरानन्दाः ते ये शतं प्रजापतेरानन्दाः ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः स एको ब्रह्मण आनन्दः स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य स यश्चायं पुरुषे स यश्चायं पुरुषे स यश्चायं पुरुषे यश्चासावादित्ये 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 स एकः स एकः स एकः स य एवंवित् स य एवंवित् स य एवंवित् अस्माल्लोकात् प्रेत्य अस्माल्लोकात् प्रेत्य अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति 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 एतं प्राणमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति
एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति మొదటి నుంచి ఇక్కడ వరకు ఒకసారి మనం కలిపి చెప్పుకుందాం. भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमागुंसा भवति युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते एष तं मानुष आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तमाजानजानान् देवानामानन्दाः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य चाकामः तस्य ते एष तं कर्मदेवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते एष तं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामः तस्य स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवंवित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह अप्राप्य मनसा सह अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति न बिभेति कुतश्च नेति
न बिभेति कुतश्च नेति एतगुं हवावन तपति एतगुं हवावन तपति एतगुं हवावन तपति किमहगुं साधुना करवम् किमहगुं साधुना करवम् किमहगुं साधुना करवम् किमहं पापमकरवमिति किमहं पापमकरवमिति किमहं पापमकरवमिति स य एवं विद्वानेते स य एवं विद्वानेते स य एवं विद्वानेते आत्मानग्गस्पृणुते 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 स य एवं विद्वानेते आत्मानग्गस्पृणुते स य एवं विद्वानेते आत्मानग्गस्पृणुते स य एवं विद्वानेते आत्मानग्गस्पृणुते उभे ह्येवैष एते आत्मानग्गस्पृणुते उभे ह्येवैष एते आत्मानग्गस्पृणुते उभे ह्येवैष एते आत्मानग्गस्पृणुते य एवं वेद य एवं वेद य एवं वेद इत्युपनिषत् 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 మనం ఈ పారాగ్రాఫ్ మొత్తం ఒకసారి చెప్పుకుందాం. यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं हवावन तपति किमहगुं साधुना करवम् किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्गस्पृणुते उभे ह्येवैष एते आत्मानग्गस्पृणुते य एवं वेद इत्युपनिषत् सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः. బ్రహ్మానందవల్లిలోని 4వ ఆఖరి భాగం ఈరోజు మనందరం నేర్చుకోవడం జరిగింది. క్లాస్ ముగించే ముందు మరొక మారు ఈ బ్రహ్మానందవల్లిలోని ఆఖరి భాగం చెప్పుకుందాం. వచ్చే భాగంలో బ్రహ్మానందవల్లి యొక్క పూర్తి చాంటింగ్ పఠనం మనం తెలుసుకుందాం. भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमागुंसा भवति युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुष आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः
श्रोत्रियस्य चाकामः तस्य ते ये शतमाजानजानान् देवानामानन्दाः स एकः कर्म देवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य चाकामः तस्य ते ये शतं कर्म देवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मणानन्दः श्रोत्रियस्य चाकामः तस्य शयश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवंवित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं हवावन तपति किमहगुं साधुना करवं किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्स्पृणुते उभे ह्येवैष एते आत्मानग्स्पृणुते य एवं वेद इत्युपनिषत् सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु ॐ शान्ति शान्ति शान्तिः।